वेदों की वाणी, स्तोत्रों का ज्ञान, कर्मकांड का पावन विधान। सब्सक्राइब करें परमार्थ एस्ट्रो चैनल को नित्य ऐसे ही वीडियो देखने के लिए। वैरिनाशनम कालिका कवचम श्री गणेशाय नमः। कैलासशिखरारूढ़ं शंकरं वरदं शिवं देवी पप्रच्छ सर्वज्ञं सर्वदेवमहेश्वरं। पार्वत्युवाच भगवन् देवदेवेश देवानां भोगद प्रभो प्रब्रूहि मे महादेव गोप्यं चेद्यदि हे प्रभो। शत्रूणां येन नाशः स्यादात्मनो रक्षणं भवेत् परमैश्वर्यमतुलं लभेद्येन हि तद्वद। भैरव उवाच वक्ष्यामि ते महादेवी सर्वधर्मविदां वरे अद्भुतं कवचं देव्याः सर्वकामप्रसाधकं विशेषतः शत्रुनाशं सर्वरक्षाकरं नृणां सर्वारिष्टप्रशमनं सर्वाभद्रविनाशनं सुखदं भोगदं चैव वशीकरणमुत्तमम्। शत्रुसङ्घाः क्षयं यान्ति भवन्ति व्याधिपीडिताः दुःखिनो ज्वरिणश्चैव स्वाभीष्टद्रोहिणस्तथा भोगमोक्षं प्रदं चैव कालिका कवचं पठेत् विनियोगः। ॐ अस्य श्रीकालिका कवचस्य भैरवऋषिः अनुष्टुप् छन्दः। श्रीकालिका देवता शत्रुसंहारार्थजपे विनियोगः। ध्यानम् ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललज्जिह्वां पूर्णचन्द्रनिभाननां नीलोत्पलदलश्यामां शत्रुसंघविदारिणीं नरमुण्डं तथा खड्गं कमलं च वरं तथा निर्भयां रक्तवदनां दष्ट्रालीघोररूपिणीं शाट्टहासाननां देवीं सर्वदां च दिगम्बरीं शवासनस्थितां कालीं मुण्डमाला विभूषिताम् इति ध्यात्वा महाकालीं ततस्तु कवचं पठेत्। ॐ कालिका घोररूपाढ्या सर्वकामप्रदा शुभा सर्वदेवस्तुता देवी शत्रुनाशं करोतु मे। ॐ ह्रीं ह्रीं रूपिणीं चैव ह्रां ह्रीं ह्रां रूपिणीं तथा ह्रां ह्रीं क्षौं क्षौं स्वरूपा सा सदा शत्रून् विदारयेत्। श्रीं ह्रीं ऐं रूपिणी देवी भवबन्धविमोचनी हुं रूपिणी महाकाली रक्षास्मान् देवी सर्वदा। यया शुम्भो हतो दैत्यो निशुम्भश्च महासुरः वैरिनाशाय वन्दे तां कालिकां शङ्करप्रियां। ब्राह्मीं शैवी वैष्णवी च वाराही नारसिंहिका कौमार्यैन्द्री च चामुण्डा खादन्तु मम विद्विषः। सुरेश्वरी घोररूपा चण्डमुण्डविनाशिनी मुण्डमालावृताङ्गी च सर्वतः पातु मां सदा। ह्रीं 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 कालिके घोरे दष्ट्रेव रुधिरप्रिये रुधिरापूर्णवक्त्रे च रुधिरेणावृतस्तनी। मम शत्रून् खादय खादय हिंस हिंस मारय मारय भिन्धि भिन्धि छिन्धि छिन्धि उच्चाटय उच्चाटय द्रावय द्रावय
शोषय शोषय स्वाहा। ह्रां ह्रीं कालिकायै मदीयशत्रून् समर्पयामि स्वाहा। ॐ जय जय किरि किरि किटि किटि कट कट मर्द मर्द मोहय मोहय हर हर मम रिपून् ध्वंस ध्वंस। भक्षय भक्षय त्रोटय त्रोटय यातु धानान्। चामुण्डे सर्वजनान् राज्ञो राजपुरुषान्। स्त्रियो मम वश्यान् कुरु कुरु। तनु तनु धान्यं धनं मेष्वान् गजान् रत्नानि। दिव्यकामिनीः पुत्रान् राजश्रियं देहि। यक्ष क्षां छीं छूं छैं छौं छः स्वाहा। इत्येतत् कवचं दिव्यं कथितं शम्भुना पुरा। ये पठन्ति सदा तेषां ध्रुवं नश्यन्ति शत्रवः। वैरिणः प्रलयं यान्ति व्याधिताया भवन्ति। बलहीनाः पुत्रहीनाः शत्रवस्तस्य सर्वदा। सहस्रपठनात् सिद्धिः कवचस्य भवेत्तदा। तत्कार्याणि च सिद्ध्यन्ति यथा शङ्करभाषितम्। शमशानाङ्गारमादाय चूर्णं कृत्वा प्रयत्नतः। पादोदकेन पिष्ट्वा तल्लिखेल्लोहशलाकया। भूमौ शत्रुनहीनरूपा नुत्तरा शिरसस्तथा। हस्तं दत्त्वा तु हृदये कवचं तु स्वयं पठेत्। शत्रोः प्राणप्रियष्ठां तु कुर्यान्मन्त्रेण मन्त्रवेत्। हन्यादस्त्रं प्रहारेण शत्रो गच्छयमक्षयम्। ज्वलदङ्गारतापेन भवन्ति ज्वरिता भृशम्। प्राक्षणैर्वामपादेन दरिद्रो भवति ध्रुवम्। वैरिनाशकरं प्रोक्तं कवचं वश्यकारकम्। परमैश्वर्यदं चैव पुत्रपौत्रादिवृद्धिदम्। प्रभातसमये चैव पूजाकाले च यत्नतः। सायङ्काले तथा पाठात् सर्वसिद्धिर्भवेद्ध्रुवम्। शत्रुरुच्चाटनं याति देशाद्वा विच्युतो भवेत्। पश्चात् किङ्करतामेति सत्यं सत्यं न संशयः। शत्रुनाशकरे देवे सर्वसम्पत्करे शुभे। सर्वदेवस्तुते देवी कालिके त्वां नमाम्यहम्। सर्वदेवस्तुते देवी कालिके त्वां नमाम्यहम्। श्रीगणेशाय नमः। कैलासशिखरारूढं शङ्करं वरदं शिवं। देवी पप्रच्छ सर्वज्ञं सर्वदेवमहेश्वरं। पार्वत्युवाच भगवन् देवदेवेश देवानां भोगदप्रभो। प्रब्रूहि मे महादेव गोप्यं चेद्यदि हे प्रभो। शत्रूणां येन नाशः स्यादात्मनो रक्षणं भवेत्। परमैश्वर्यमतुलं लभेद्येन हि तद्वद। भैरव उवाच वक्ष्यामि ते महादेवी सर्वधर्मविदां वरे। अद्भुतं कवचं देव्याः सर्वकामप्रसाधकम्। विशेषतः शत्रुनाशं सर्वरक्षाकरं नृणां। सर्वारिष्टप्रशमनं सर्वाभद्रविनाशनं। सुखदं भोगदं चैव वशीकरणमुत्तमम्। शत्रुसङ्घाः क्षयं यान्ति भवन्ति व्याधिपीडिताः। दुःखिनो ज्वरिणश्चैव स्वाभीष्टद्रोहिणस्तथा। भोगमोक्षं प्रदं चैव कालिका कवचं पठेत्। विनियोगः ॐ अस्य श्रीकालिका कवचस्य भैरवऋषिः अनुष्टुप् छन्दः
श्रीकालिका देवता शत्रुसंहारार्थजपे विनियोगः। ध्यानम्। ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललज्जिह्वां पूर्णचन्द्रनिभाननां नीलोत्पलदलश्यामां शत्रुसंघविदारिणीं नरमुण्डं तथा खड्गं कमलं च वरं तथा निर्भयां रक्तवदनां दष्ट्रालीघोररूपिणीं शाट्टहासाननां देवीं सर्वदां च दिगम्बरीं शवासनस्थितां कालीं मुण्डमाला विभूषिताम् इति ध्यात्वा महाकालीं ततस्तु कवचं पठेत्। ॐ कालिका घोररूपाढ्या सर्वकामप्रदा शुभा सर्वदेवस्तुता देवी शत्रुनाशं करोतु मे। ॐ ह्रीं ह्रीं रूपिणीं चैव ह्रां ह्रीं ह्रां रूपिणीं तथा ह्रां ह्रीं क्षौं क्षौं स्वरूपा सा सदा शत्रून् विदारयेत्। श्रीं ह्रीं ऐं रूपिणी देवी भवबन्धविमोचनी हुं रूपिणी महाकाली रक्षास्मान् देवी सर्वदा। यया शुम्भो हतो दैत्यो निशुम्भश्च महासुरः वैरिनाशाय वन्दे तां कालिकां शङ्करप्रियां। ब्राह्मीं शैवी वैष्णवी च वाराही नारसिंहिका कौमार्यैन्द्री च चामुण्डा खादन्तु मम विद्विषः। सुरेश्वरी घोररूपा चण्डमुण्डविनाशिनी मुण्डमालावृताङ्गी च सर्वतः पातु मां सदा। ह्रीं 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 कालिके घोरे दंष्ट्रेव रुधिरप्रिये रुधिरापूर्णवक्त्रे च रुधिरेणावृतस्तनी मम शत्रून् खादय खादय हिंस हिंस मारय मारय भिन्धि भिन्धि छिन्धि छिन्धि उच्चाटय उच्चाटय द्रावय द्रावय शोषय शोषय स्वाहा। ह्रां ह्रीं कालिकायै मदीयशत्रून् समर्पयामि स्वाहा। ॐ जय जय किरि किरि किटि किटि कट कट मर्द मर्द मोहय मोहय हर हर मम रिपून् ध्वंस ध्वंस भक्षय भक्षय त्रोटय त्रोटय यातु धानान् चामुण्डे सर्वजनान् राज्ञो राजपुरुषान् स्त्रियो मम वश्यान् कुरु कुरु तनु तनु धान्यं धनं मेष्वान् गजान् रत्नानि दिव्यकामिनीः पुत्रान् राजश्रियं देहि। यच्छ छां छीं छूं छैं छौं छः स्वाहा। इत्येतत् कवचं दिव्यं कथितं शम्भुना पुरा। ये पठन्ति सदा तेषां ध्रुवं नश्यन्ति शत्रवः। वैरिणः प्रलयं यान्ति व्याधिताया भवन्ति हि बलहीनाः पुत्रहीनाः शत्रवस्तस्य सर्वदा। सहस्रपठनात् सिद्धिः कवचस्य भवेत्तदा। तत्कार्याणि च सिद्ध्यन्ति यथा शङ्करभाषितम्। शमशानाङ्गारमादाय चूर्णं कृत्वा प्रयत्नतः पादोदकेन पिष्ट्वा तल्लिखेल्लोहशलाकया भूमौ शत्रुनहीनरूपा नुत्तरा शिरसस्तथा। हस्तं दत्त्वा तु हृदये कवचं तु स्वयं पठेत्। शत्रोः प्राणप्रियष्ठां तु कुर्यान्मन्त्रेण मन्त्रवेत्। हन्यादस्त्रं प्रहारेण शत्रो गच्छयमक्षयम्। ज्वलदङ्गारतापेन
भवन्ति ज्वरिता भृशं प्राक्षणैर्वामपादेन दरिद्रो भवति ध्रुवं वैरिनाशकरं प्रोक्तं कवचं वश्यकारकं परमैश्वर्यदं चैव पुत्रपौत्रादिवृद्धिदं प्रभातसमये चैव पूजाकाले च यत्नतः सायंकाले तथा पाठात् सर्वसिद्धिर्भवेत् ध्रुवं शत्रुरुच्चाटनं याति देशाद्वा विच्युतो भवेत् पश्चात् किंकरतामेति सत्यं सत्यं न संशयः शत्रुनाशकरे देवी सर्वसम्पत्करे शुभे सर्वदेवस्तु ते देवी कालिके त्वां नमाम्यहम् सर्वदेवस्तु ते देवी कालिके त्वां नमाम्यहम्। श्रीगणेशाय नमः। कैलासशिखरारूढं शङ्करं वरदं शिवं देवी पप्रच्छ सर्वज्ञं सर्वदेवमहेश्वरं पार्वत्युवाच भगवन् देवदेवेश देवानां भोगदप्रभो प्रब्रूहि मे महादेव गोप्यं चेद्यदि हे प्रभो शत्रूणां येन नाशः स्यादात्मनो रक्षणं भवेत् परमैश्वर्यमतुलं लभेद्येन हि तद्वद। भैरव उवाच वक्ष्यामि ते महादेवी सर्वधर्मविदां वरे अद्भुतं कवचं देव्याः सर्वकामप्रसाधकं विशेषतः शत्रुनाशं सर्वरक्षाकरं नृणां सर्वारिष्टप्रशमनं सर्वाभद्रविनाशनं सुखदं भोगदं चैव वशीकरणमुत्तमम् शत्रुसङ्घाः क्षयं यान्ति भवन्ति व्याधिपीडिताः दुःखिनो ज्वरिणश्चैव स्वाभीष्टद्रोहिणस्तथा भोगमोक्षं प्रदं चैव कालिका कवचं पठेत् विनियोगः। ॐ अस्य श्रीकालिका कवचस्य भैरवऋषिः अनुष्टुप् छन्दः श्रीकालिका देवता शत्रुसंहारार्थजपे विनियोगः। ध्यानम् ॐ ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललज्जिह्वां पूर्णचन्द्रनिभाननां नीलोत्पलदलश्यामां शत्रुसंघविदारिणीं नरमुण्डं तथा खड्गं कमलं च वरं तथा निर्भयां रक्तवदनां दष्ट्रालीघोररूपिणीं शाट्टहासाननां देवीं सर्वदां च दिगम्बरीं शवासनस्थितां कालीं मुण्डमाला विभूषिताम् इति ध्यात्वा महाकालीं ततस्तु कवचं पठेत्। ॐ कालिका घोररूपाढ्या सर्वकामप्रदा शुभा सर्वदेवस्तुता देवी शत्रुनाशं करोतु मे। ॐ ह्रीं ह्रीं रूपिणीं चैव ह्रां ह्रीं ह्रां रूपिणीं तथा ह्रां ह्रीं क्षौं क्षौं स्वरूपा सा सदा शत्रून् विदारयेत्। श्रीं ह्रीं ऐं रूपिणी देवी भवबन्धविमोचनी हुं रूपिणी महाकाली रक्षास्मान् देवी सर्वदा। यया शुम्भो हतो दैत्यो निशुम्भश्च महासुरः वैरिनाशाय वन्दे तां कालिकां शङ्करप्रियां। ब्राह्मीं शैवी वैष्णवी च
वाराही नारसिंहिका कौमार्यैन्द्री च चामुण्डा खादन्तु मम विद्विषः सुरेश्वरी घोररूपा चण्डमुण्डविनाशिनी मुण्डमालावृताङ्गी च सर्वतः पातु मां सदा ह्रीं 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 कालिके घोरे दंष्ट्रेव रुधिरप्रिये रुधिरापूर्णवक्त्रे च रुधिरेणावृतस्तनी मम शत्रून् खादय खादय हिंस हिंस मारय मारय भिन्धि भिन्धि छिन्धि छिन्धि उच्चाटय उच्चाटय द्रावय द्रावय शोषय शोषय स्वाहा ह्रां ह्रीं कालिकायै मदीयशत्रून् समर्पयामि स्वाहा ॐ जय जय किरि किरि किटि किटि कट कट मर्द मर्द मोहय मोहय हर हर मम रिपून् ध्वंस ध्वंस भक्षय भक्षय त्रोटय त्रोटय यातु धानान् चामुण्डे सर्वजनान् राज्ञो राजपुरुषान् स्त्रियो मम वश्यान् कुरु कुरु तनु तनु धान्यं धनं मेष्वान् गजान् रत्नानि दिव्यकामिनीः पुत्रान् राजश्रियं देहि यक्ष छां छीं छूं छैं छौं छः स्वाहा इत्येतत् कवचं दिव्यं कथितं शम्भुना पुरा ये पठन्ति सदा तेषां ध्रुवं नश्यन्ति शत्रवः वैरिणः प्रलयं यान्ति व्याधिताया भवन्ति बलहीनाः पुत्रहीनाः शत्रवस्तस्य सर्वदा सहस्रपठनात् सिद्धिः कवचस्य भवेत्तदा तत्कार्याणि च सिद्ध्यन्ति यथा शङ्करभाषितम् शमशानाङ्गारमादाय चूर्णं कृत्वा प्रयत्नतः पादोदकेन पिष्ट्वा तल्लिखेल्लोहशलाकया भूमौ शत्रुनहीनरूपा नुत्तरा शिरसस्तथा हस्तं दत्त्वा तु हृदये कवचं तु स्वयं पठेत् शत्रोः प्राणप्रियष्ठां तु कुर्यान्मन्त्रेण मन्त्रवेत् हन्यादस्त्रं प्रहारेण शत्रो गच्छयमक्षयम् ज्वलदङ्गारतापेन भवन्ति ज्वरिता भृशम् प्राक्षणैर्वामपादेन दरिद्रो भवति ध्रुवम् वैरिनाशकरं प्रोक्तं कवचं वश्यकारकम् परमैश्वर्यदं चैव पुत्रपौत्रादिवृद्धिदम् प्रभातसमये चैव पूजाकाले च यत्नतः सायङ्काले तथा पाठात् सर्वसिद्धिर्भवेद्ध्रुवम् शत्रुरुच्चाटनं याति देशाद्वा विच्युतो भवेत् पश्चात् किङ्करतामेति सत्यं सत्यं न संशयः शत्रुनाशकरे देवे सर्वसम्पत्करे शुभे सर्वदेवस्तु ते देवी कालिके त्वां नमाम्यहम् सर्वदेवस्तु ते देवी कालिके त्वां नमाम्यहम् श्रीरुद्रयामले कालिकाकल्पे वैरिहरम् अश्मशानकाल्याः अथवा कालिका कवचम संपूर्णम। इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। जय माँ काली।